श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुर्गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णः हेरम्भस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुर्गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णः हेरम्भस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुर्गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णः हेरम्भस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुर्गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णः हेरम्भस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुर्गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णः हेरम्भस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुर्गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णः हेरम्भस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुर्गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णः
हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति।
श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुर्गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णः हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुर्गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णः हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुर्गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णः हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुर्गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णः हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुर्गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णः हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुर्गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णः हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुर्गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णः
हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः।
స్వస్తి. శ్రీగణేశాయ నమః. సుముఖశ్చైకదంతశ్చ కపిలో గజకర్ణకః లంబోదరశ్చ వికటః విఘ్నరాజోర్వినాయక ధూమ్రకేతుర్గణాధ్యక్ష ఫాలచంద్రో గజానన వక్రతుండశూర్పకర్ణ హేరంభస్కందపూర్వజ షోడశైతాని నామాని యః పఠేత్ శృణుయాదపి విద్యారంభే వివాహే చ ప్రవేశే నిర్గమే తతా సంగ్రామే సర్వకార్యేషు విఘ్నస్తస్య న జాయతే. శ్రీమన్మహాగణాధిపతయే నమః. స్వస్తి. శ్రీగణేశాయ నమః. సుముఖశ్చైకదంతశ్చ కపిలో గజకర్ణకః లంబోదరశ్చ వికటః విఘ్నరాజోర్వినాయక ధూమ్రకేతుర్గణాధ్యక్ష ఫాలచంద్రో గజానన వక్రతుండశూర్పకర్ణ హేరంభస్కందపూర్వజ షోడశైతాని నామాని యః పఠేత్ శృణుయాదపి విద్యారంభే వివాహే చ ప్రవేశే నిర్గమే తతా సంగ్రామే సర్వకార్యేషు విఘ్నస్తస్య న జాయతే. శ్రీమన్మహాగణాధిపతయే నమః. స్వస్తి. శ్రీగణేశాయ నమః. సుముఖశ్చైకదంతశ్చ కపిలో గజకర్ణకః లంబోదరశ్చ వికటః విఘ్నరాజోర్వినాయక ధూమ్రకేతుర్గణాధ్యక్ష ఫాలచంద్రో గజానన వక్రతుండశూర్పకర్ణ హేరంభస్కందపూర్వజ షోడశైతాని నామాని యః పఠేత్ శృణుయాదపి విద్యారంభే వివాహే చ ప్రవేశే నిర్గమే తతా సంగ్రామే సర్వకార్యేషు విఘ్నస్తస్య న జాయతే. శ్రీమన్మహాగణాధిపతయే నమః. స్వస్తి. శ్రీగణేశాయ నమః. సుముఖశ్చైకదంతశ్చ కపిలో గజకర్ణకః లంబోదరశ్చ వికటః విఘ్నరాజోర్వినాయక ధూమ్రకేతుర్గణాధ్యక్ష ఫాలచంద్రో గజానన వక్రతుండశూర్పకర్ణ హేరంభస్కందపూర్వజ షోడశైతాని నామాని యః పఠేత్ శృణుయాదపి విద్యారంభే వివాహే చ ప్రవేశే నిర్గమే తతా సంగ్రామే సర్వకార్యేషు విఘ్నస్తస్య న జాయతే. శ్రీమన్మహాగణాధిపతయే నమః. స్వస్తి. శ్రీగణేశాయ నమః. సుముఖశ్చైకదంతశ్చ కపిలో గజకర్ణకః లంబోదరశ్చ వికటః విఘ్నరాజోర్వినాయక ధూమ్రకేతుర్గణాధ్యక్ష ఫాలచంద్రో గజానన వక్రతుండశూర్పకర్ణ హేరంభస్కందపూర్వజ షోడశైతాని నామాని యః పఠేత్ శృణుయాదపి విద్యారంభే వివాహే చ ప్రవేశే నిర్గమే తతా సంగ్రామే సర్వకార్యేషు విఘ్నస్తస్య న జాయతే. శ్రీమన్మహాగణాధిపతయే నమః. స్వస్తి. శ్రీగణేశాయ నమః. సుముఖశ్చైకదంతశ్చ కపిలో గజకర్ణకః లంబోదరశ్చ వికటః విఘ్నరాజోర్వినాయక ధూమ్రకేతుర్గణాధ్యక్ష ఫాలచంద్రో గజానన వక్రతుండశూర్పకర్ణ హేరంభస్కందపూర్వజ షోడశైతాని నామాని యః పఠేత్ శృణుయాదపి విద్యారంభే వివాహే చ ప్రవేశే నిర్గమే తతా సంగ్రామే సర్వకార్యేషు విఘ్నస్తస్య న జాయతే. శ్రీమన్మహాగణాధిపతయే నమః. స్వస్తి. శ్రీగణేశాయ నమః. సుముఖశ్చైకదంతశ్చ కపిలో గజకర్ణకః లంబోదరశ్చ వికటః విఘ్నరాజోర్వినాయక ధూమ్రకేతుర్గణాధ్యక్ష
फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते।
श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुर्गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णः हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुर्गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णः हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुर्गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णः हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुर्गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णः हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुर्गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णः हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुर्गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णः हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः
धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु
विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुर्गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णः हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुर्गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णः हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुर्गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णः हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुर्गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णः हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुर्गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णः हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुर्गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णः हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः
लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च
प्रवेशे निर्गमे तथा संग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुर्गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णः हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुर्गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णः हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुर्गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णः हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुर्गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णः हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुर्गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णः हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायकः धूम्रकेतुर्गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णः हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः।
सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि
यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति।
श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा
हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति।
श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा
हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति। श्रीगणेशाय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटः विघ्नराजोर्विनायका धूम्रकेतुर्गणाध्यक्षा फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः।
స్వస్తి. శ్రీగణేశాయ నమః. సుముఖశ్చైకదంతశ్చ కపిలో గజకర్ణకః లంబోదరశ్చ వికటः విఘ్నరాజోర్వినాయకः ధూమ్రకేతుర్గణాధ్యక్ష ఫాలచంద్రో గజానన వక్రతుండశూర్పకర్ణ హేరంభస్కందపూర్వజ షోడశైతాని నామాని యః పఠేత్ శృణుయాదపి విద్యారంభే వివాహే చ ప్రవేశే నిర్గమే తథా సంగ్రామే సర్వకార్యేషు విఘ్నస్తస్య న జాయతే. శ్రీమన్మహాగణాధిపతయే నమః. స్వస్తి. శ్రీగణేశాయ నమః. సుముఖశ్చైకదంతశ్చ కపిలో గజకర్ణకః లంబోదరశ్చ వికటः విఘ్నరాజోర్వినాయకः ధూమ్రకేతుర్గణాధ్యక్ష ఫాలచంద్రో గజానన వక్రతుండశూర్పకర్ణ హేరంభస్కందపూర్వజ షోడశైతాని నామాని యః పఠేత్ శృణుయాదపి విద్యారంభే వివాహే చ ప్రవేశే నిర్గమే తథా సంగ్రామే సర్వకార్యేషు విఘ్నస్తస్య న జాయతే. శ్రీమన్మహాగణాధిపతయే నమః. స్వస్తి. శ్రీగణేశాయ నమః. సుముఖశ్చైకదంతశ్చ కపిలో గజకర్ణకః లంబోదరశ్చ వికటः విఘ్నరాజోర్వినాయకः ధూమ్రకేతుర్గణాధ్యక్ష ఫాలచంద్రో గజానన వక్రతుండశూర్పకర్ణ హేరంభస్కందపూర్వజ షోడశైతాని నామాని యః పఠేత్ శృణుయాదపి విద్యారంభే వివాహే చ ప్రవేశే నిర్గమే తథా సంగ్రామే సర్వకార్యేషు విఘ్నస్తస్య న జాయతే. శ్రీమన్మహాగణాధిపతయే నమః. స్వస్తి. శ్రీగణేశాయ నమః. సుముఖశ్చైకదంతశ్చ కపిలో గజకర్ణకః లంబోదరశ్చ వికటः విఘ్నరాజోర్వినాయకः ధూమ్రకేతుర్గణాధ్యక్ష ఫాలచంద్రో గజానన వక్రతుండశూర్పకర్ణ హేరంభస్కందపూర్వజ షోడశైతాని నామాని యః పఠేత్ శృణుయాదపి విద్యారంభే వివాహే చ ప్రవేశే నిర్గమే తథా సంగ్రామే సర్వకార్యేషు విఘ్నస్తస్య న జాయతే. శ్రీమన్మహాగణాధిపతయే నమః. స్వస్తి. శ్రీగణేశాయ నమః. సుముఖశ్చైకదంతశ్చ కపిలో గజకర్ణకః లంబోదరశ్చ వికటः విఘ్నరాజోర్వినాయకः ధూమ్రకేతుర్గణాధ్యక్ష ఫాలచంద్రో గజానన వక్రతుండశూర్పకర్ణ హేరంభస్కందపూర్వజ షోడశైతాని నామాని యః పఠేత్ శృణుయాదపి విద్యారంభే వివాహే చ ప్రవేశే నిర్గమే తథా సంగ్రామే సర్వకార్యేషు విఘ్నస్తస్య న జాయతే. శ్రీమన్మహాగణాధిపతయే నమః. స్వస్తి. శ్రీగణేశాయ నమః. సుముఖశ్చైకదంతశ్చ కపిలో గజకర్ణకః లంబోదరశ్చ వికటः విఘ్నరాజోర్వినాయకः ధూమ్రకేతుర్గణాధ్యక్ష ఫాలచంద్రో గజానన వక్రతుండశూర్పకర్ణ హేరంభస్కందపూర్వజ షోడశైతాని నామాని యః పఠేత్ శృణుయాదపి విద్యారంభే వివాహే చ ప్రవేశే నిర్గమే తథా సంగ్రామే సర్వకార్యేషు విఘ్నస్తస్య న జాయతే. శ్రీమన్మహాగణాధిపతయే నమః. స్వస్తి. శ్రీగణేశాయ నమః. సుముఖశ్చైకదంతశ్చ కపిలో గజకర్ణకః లంబోదరశ్చ వికటः విఘ్నరాజోర్వినాయకः ధూమ్రకేతుర్గణాధ్యక్ష
फालचन्द्रो गजानना वक्रतुण्डशूर्पकर्णा हेरम्भस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्रीमन्महागणाधिपतये नमः। स्वस्ति।